ओम सहना भवतु सहनो भुनक्तु सह वीर्यङ्करमावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शान्ति शान्ति शान्तिः। हरिः ओम प्रगर्वै वारुणिः वरुणं पितरमुपससार अधीः भगवो ब्रह्मेति तस्मा एतद्प्रोवाच अन्नं प्राणं चक्षुश्रोत्रं मनोवाचमिति तगम्होवाच यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ते यत्प्रयन्त्यभिसंविशन्ति तद्विजिज्ञासस्व तद्ब्रह्मेति सतपोतप्यत सदवस्तत्वा अन्नं ब्रह्मेति व्यजान अन्नाद्येव खल्विमानि भूतानि जायन्ते अन्नेन जातानि जीवन्ते अन्नं प्रयन्त्यभिसंविशन्तेति तद्विज्ञाय पुनरेव वरुणं पितरमुपससार अधीः भगवो ब्रह्मेति ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति सतवस्तथा प्राणो ब्रह्मेति व्यजान प्राणाद्येव खल्वानि भूतानि जायन्ते प्राणेन जातानि जीवन्ति प्राणं प्रयन्त्यभिसंविशन्ति तद्विज्ञाय पुनरेव